मुद्राहारी जलक्षोपनक्षितधारहरोपरः नखदंशाच कृष्णभक्तो भजनभक्तः सर्पः कल्पदवृत्तशतमोत्तमान् महानिर्महाभोगो महाभागो महाकृतः महाकारो महाज्योति महातेजः महात्मिः महाकर्मा महानादो महामित्रो महामतिः महाशिवो महोदारो महादेवात्मको कृष्णकर्मा तीव्रकर्मार्पणभक्तभागमः अम्बोजनं घनसिंहोनस्य धर्मप्रमोदनः इदामित्रो जगित्तामब्दिगवाजवाहनः ईगदादाहस्रांशरमुकुन्दो भोजदक्षिणः सिद्धार्थसिद्ध्यदसिद्धसङ्कल्पसिद्ध्यहेतुतः सप्तपातावरणसप्तऋषिगणवन्दितः सप्ताब्जलङ्घनावीरसप्तद्वीपोरमण्डलः सप्ताङ्गराशिशुरसप्तमात्रणिजेतः सप्तलोकैकमुगुणसप्तहोतास्त्राश्रयः सप्तस्मिंसोनिसप्तस्मिंसदक्षिणाश्रयः सप्तनामोपगीतश्चतुर्वादारसंश्रयः मेधाभिषेकदक्षोकहारिदौस्था पुत्रभोक्तः देवाग्निकर्षम्भवतश्चित्तप्रधानः पराभिचारधमनोत्पन्नोरन्धनोक्षरः नमस्कार्गराधारो नमस्कारनिकेतनः नरनारायणस्य नरनाथो महेश्वरः नेतदैवविजयगद्गीतार्थिः बहुयोजनस्तीर्णपुष्पचाराग्रः दुष्टग्रहणेन्द्राचार्यादिग्रहात्मकः द्वारग्रहविनाशेष धर्मो नैराग्रभाकरः उग्रगुप्त्योग्रवेदश्चौग्रणेन्द्रशिरप्रभौ शतमञ्जस्तुश्चित्तस्तोकमहामरः सुमत्वगुणजातिकर्तिक्रोक्षवनाशः ब्रह्मेश्वरः मेघनाथो मेघरूपो मेघविष्णुनिवारकः मेघजीवनहेतुमेघश्यामुत्तरात्मकः समीर्गणयोगोऽध्यार्गः अमोघोमो भक्तिश्चैष्टदोनशनोकः अद्वमध्यापहारी समर्थोमेकः अर्धे धन्यजुराराजचन्द्रैकाशः शङ्करजनासिद्धात्मा विद्यासुरेश्वरः अजरोद्धारकोऽन्यत्रिपुत्रामनार्थिः आनन्दप्रमान्दोमत्यपूर्णोदृश्यमः कराहोनारजन्मश्चपामलोनाजनरत्निजः रामकृष्णस्य गोपशङ्कर्षी रामाश्रयो हरः सन्ध्ये गङ्गीत्यन्ते जगनेशो गणदेवतः धर्मात्यक्षराध्यक्षो विश्रमो जगदाम्बरिः जगन्नाथकविश्रेष्ठसर्वावासुदाश्रयः सुग्रीवादिष्टशान्तसर्वकर्मा प्रभङ्गमः नकदात्तरकृष्णनखादिदक्षार्कः सुजरसुधनस्तेजोपादकष्करः स्वर्णवर्णावराज्यस्तरामपूज्यधनाशनः दैवजदेवदैवज्यगरणस्पन्नवोगुरुः विद्यारामहदारादिगर्भः प्रभुतभेदनः पश्चाङ्गोपत्रजयन्तभक्तोपत्रजदारकः यथाक्षोनिस्तेगोशालामादित्यभास्करः प्रौढस्तावस्तमनोभक्तदानदारकः शरणन्दीपनन्दोक्तानादादयश्चरः विश्वश्चौष्टाभ्यः प्रवणासुतः पावनकमनस्तान्तोभक्ताकसहनावरः मेघनाथर्मेघनाथंसराक्षरः शरत्किलोनिमीरात्मवानरशस्त्रान्तिः मेघन्तश्चगण्डसहनाजितः अर्थोरस्मृतर्भोदेवसंहतनाशनः आध्यात्मविद्याधारिताध्यात्मविदस्त्रीः अकल्मयसत्यैकसत्यकसत्यवोचरः सत्यकथसत्यरोगसत्यंगत्यपराक्रमः अञ्जनाप्राणमङ्गत्यवादिवंशोद्भवस्थितिः भद्रयोगोरयोगसरोगसरो नयनाकंससूक्ष्मदर्शनाब्जितोजिगः रामसिंहण्डदौरसप्रदेवक्रमः अम्बुकण्डप्रसन्नात्मारक्षणादोपतोग्रः अम्बोषकंसेजित्तमादियोगविदाम्बरः तस्विग्रहानन्दविग्रहोन्नशासनः सौतदेशोगदचित्रयोगात्मजगदग्रः योगदैत्यो योगवर्गायोगजानर्चकम्बरः हराराजविकारान्तकान्तोदविग्रहः विलोकनोदर्शनसंस्कृतप्रमेश्वरः विश्वजङ्गदृष्टगानशिखाधरः निजर्मांशरणाथनारायणपराजनः विश्वर्भविष्णुदेवता हरविश्राणकृष्णकम्पनः भूमिकम्पनः गुरुप्रभाः श्रोत्रात्मनितरागतिरत्रिजः राजकन्याभरिसंजयवर्णकवारभितो अनागरो भवोपाजनवाजयदेवतारः अक्षरपुरिदोलोकनाथवरचित्तभुक्तः अष्टाङ्गयोगकरदक्षन्तपुरुषितः सुतानष्टाङ्गैत्रैवृत्तावृत्मः पञ्चाक्षरगुरकुङ्कुमात्रगौरचिनध्वजः योगदेवन्दमञ्जश्रीसूक्ष्मन्तविक्रमः ब्रह्मचारीन्द्रियरवित्मकः अप्रपञ्चराजारशूरनयनविदारकः शुद्धप्रमोदशान्तदत्तजिह्वार्थरः अवस्तार्गदाधारप्रत्यप्रधानगायितः सत्यप्रधानः सप्तभजहंसाप्रमुखः अष्टमोक्षरो विरोधपुरशङ्करः लोकजगर्महादेवसत्यवेदमहार्दः सन्ध्यप्रजिस्तदन्तर्यमेकदेशमप्रियः दोहान्तर्विच्छन्तिजपुरप्रतीश्वरः परभुत्वरः सर्वकर्मपरप्रदः धर्माद्यन्तो धर्मपदः धर्मो धर्मप्रदोपदः पञ्चपञ्चरत्नकारकब्रह्मनिग्रहः धर्मार्कप्रतिदत्तेन सर्वदर्शनग्रहणः भूत्यस्वानस्तरस्योदीमादेकत्वनिशाचरः दत्ताम्बरवर्तमालाभूषणः अनमादेशभाङ्गस्वेतस्वेदान्तरोज्वा विलोजिकपदेवारसहस्रकनक्षिः शाकनीलाग्नेयक्षरक्षो भूतगभञ्जनः सत्योजातकामतज्ञानमोत्तरशंकरः शम्भुदेगाकारभौमविष्टभक्तप्रभङ्गमः विदत्नवदन्त्रज्ञपौरुषेवदत्तः सर्वलक्ष्मीप्रदश्रीमानन्दरप्रियवीरः विदद्विजन्तरेजानसंसारभयनाशः
उत्तम श्री परिवार श्री भूतदागनाम तो सदागतर महादेवकारं वागात्सवः नीलप्रिय नीलवर्णनेय सप्तजितोदो दामोदरो दातरन्तरात्मनोरमः श्रीरामज्ञानं श्रीरस्तायं प्रशस्तः रामनारायण तरङ्गश्चित्रजनगणामजः पुण्यश्रावपुराणकपरेशिप्रतिदार्भिः लोकस्वामी मुक्तिदाता सर्वकारणकारणः महावदो महावीर पारापारगतिर्गुरुः समस्ततपदः श्रीचातमस्तुरंसितः सीतारमेश श्रीरामवासुदेवातवत्सरः गोमाञ्जनेयात्मावं महावीरात्मावं महामदेन महावं मार्गात्मजानमहत्प्रज्ञानस्तानमध्येतादेवीप्रापरायकायाजनमहामुजोगणिताक्षेत्रे नमः सोमकर्माय भञ्जनां दर्भं समोक्षयमहाश्वत्मुतकारकां प्रज्ञाविहारां प्रजोर्जुनाजनां पवित्रदास्त्रेण पर्यन्तप्रभेदकाय नमः सर्वज्ञाविनाशने नमः भीमसेनराधिपतेन्द्रपदप्रहराय नमः सर्वलोकजाने मनोजवानं पारजातमोरस्थानन्दरमन्त्रस्वरूपतेन्द्रमन्त्रस्वरूपतेन्द्रमन्त्रस्वरूपतेन्द्रमन्त्रात्मकं नमः महाकायां प्रबोधकां राम जो राम नक्ताना कामरे गोविंदराजमा सजना गुरुदा वे समापन संस्कृत ग्रामस्य साथै महाराज मुख्यमंत्री भवन्ति नमस्ते सभां निरपत्ते महापवित्राय नमः स्वात्मने नमः रक्तदानकरणे प्रधान नमः मनकर्कटवर्कटान मुदान्तान मुदान्तान प्रसन्नाप्तं मुदावरं वेदने नोदापदादोरां जितान्ते हिमकंतं वर्त्रविद्या समुद्रवान नदी परिणाम ब्रह्मांड विकारकं पात्रस्ताग्रं पात्रज्योते देवाहमत्रविज्ञानं बहुते निष्ठां विचारं श्रीरामवासुदेवावसुरांते नामने स्वामिवाप्यन्मः नानाविधपरिमलपुष्पान्तानपजामि धूपम् वनस्पतिभवेत्कीर्नानाकं सर्वदेवानां धूपोऽयं प्रतिकृत्यतां धूपमाग्रापयामि प्रत्यक्षति ब्राह्मणः सुखमादीत बाहुराजन्यकृतः ऊरुस्तस्तिदैत्याभ्याविद्रोदादिता देवी चक्रदातवेदवद्धन्नरजन्मः द्रवश्चमश्चमावहाजीवनञ्चिष्टोभ्यः प्रत्यक्षदेवयामि योगदेवान्तरमुद्धाजनयं समर्पयामि नैवेद्यं गायत्र्या प्रोक्ष्यावृहित्या श्रीकृष्णनाम्ने स्वामियताभ्यः प्रत्यस्कारनारकेरवरानिवेदयामि ॐ प्राणापानज्ञानोदाभ्रमाणाः मध्ये मध्ये पानीयं समर्पयामि चन्द्रमामृतजातः तत्सुजाता प्राणापायजाता ॐ नैवेद्यं समर्पयामि नैवेद्यां समर्पयामि अमरावधामदे उत्तरागोरं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्धाजनयं समर्पयामि ताम्बूलं प्रकृतिरां ताम्बूलार्थं समर्पयामि नीराजनम् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णकं सहस्रवारे सर्वाणि रूपाणि चित्तिधीरः नामानि कृत्वा देवतनिदास्ते धन्पानादाधन्पानादुञ्जायेम धन्पानादेत्रासमुदो ओदयेम नक्षत्र और्पकः मन्त्रो नो धन्पानागर्भाः प्रजो ओदयेम श्रीकृष्णनादिने स्वामिदेवताभ्यो नमः नीराजनन्तर्शयामि नीराजनानन्तरं शुद्धाजनयं समर्पयामि आञ्जनेयवरदगोविन्दा गोविन्द ओम राजाधिराजाय प्रजयदायिने नमो भजन्वैति श्रवणाय पद्महे नमे कामकामाय मह्यं कामेश्वरो वैति श्रवणाय ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम तद्ब्रह्म ओम तत्साक्षिः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्रो नमः नन्तशरभूते विभाजां विष्णुमूर्तिषु संयज्ञत्वं महत्कारकं तत्सर्वं वृत्रत्वं विष्णुत्वं ब्रह्मत्वं प्रजापतिः त्वं सदा वहापोऽस्य दीर्घमतं ब्रह्मभूतोऽस्तवरं
तदेकं विष्णवे विरङ्गपति विज्ञो वै विष्णुः विज्ञेवान्ततिष्ठति श्रोत्रजहोति विष्णवे स्वाहा विज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति तद्विष्णोः परमं पदकं